यदि गुरुक्रम पारंपर्य विहीनास्ति गुरु स्युः गुरोर्लक्षणमत् इत्येव आदिमान्त्यं निवेदयेत्। आदिमान्त्य विहीनास्ति मंत्र्या स्युः शरदभ्रव। तो आकार मकार अहमर्थ पर्यवसेयत्वेनैव भवति मंत्राणां सार्थकत्वम्। यदि अहमर्थे न पर्यवस्यते आत्मज्ञाने मंत्राणां तर्हि केवलं ते तु वर्णा एव तु केवलाः। अच्छा जी। तो विवरणकारः लिखति इति क्रमाप्त्या गुरोर्जप पूजादिक क्रम प्राप्त्या इत्यर्थ। अत्र गुरोः षष्ठी इत्यनेन गुरोः यादृशः क्रमः आसादितः तया रीत्या गुरुः विद्यायां ये विद्या अत्र सर्वापि विद्याः औपनिषद ब्रह्म विद्या एव सत्। दहर विद्या, अव्यक्त प्रक्रिया, पंचकोश विवेकः, अवस्थात्रय विवेकः और किम शरीरत्रय विवेकः, पंचमहाभूत विवेकः, तो इत्यादीनि सर्वाणि ये विद्याः मतलब मधु ब्राह्मणे यद्लिखितम् अव्यक्त ब्राह्मणे यद्लिखितं तत् सर्वं भगवता परमेश्वरेण यतो हि कालेन अनुष्ठात्रीणां हीयमान विवेक बुद्धि हेतुकेन तत्र सर्वं तत्सर्वं संकोचमेष्यति इति कृत्वा परमेश्वरेण तत्सर्वं आगमरूपेण तत्सर्वं निगुम्फितम्। तो आगम क्रमे यः दीक्षितः स अंजसैव वेदस्य एतासाम् उपासनानां फलम् अपि अंजसैव प्राप्नोति। कठब्राह्मणे भगवान भाष्यकारः लिखति शर्ममावाग यत् ये तु इमाम् उपनिषद ब्रह्म विद्यां स्वात्मा भेदेन अभ्युपगच्छन्तः सन्तः तेषां रोगादि तेषां संसार रोगादि दुःखान् नितरां हातयति निशातयति इति उपनिषद उपनिपूर्वकं कुर्वन्तस्य सदेर एवं धातोः स्मरणात्। तो उपनिषद ब्रह्म विद्या एव आगमिका ब्रह्म विद्या। सत्यम् आचार्य सत्यम्। तत्र वारं वारं य एवं वेद इति वारं वारम् उच्चारितम्। अनुष्ठानातिरिक्तं ज्ञानमपि तत्र मूलमस्ति। तत्र राजगृह भोजनादिवत् राजगृह भोजनादिवत् य एवं वेद तत्र एवं जानाति अहं जानामि वेदाश्चत्वारः मामस्तमत्कृते प्रियच्छतां तन्न भवति। वेदः य एवं वेद अर्थात् य एवं उपासते। तो सर्वापि उपनिषद ब्रह्म विद्या स्वात्मार्थे अहमर्थे पर्यवसेय आत्मलाभाय भवति। तो यतो हि जनानां अधिकार अर्थित्वादि वैकल्ये जाते तत्र विवेक बुद्धि हीयमान विवेक बुद्धि हेतुकेन वैदिके अधिकारः नावशिष्टः। अतएव भगवता परमेश्वरेण तासामेव विद्यानां यथा ये अस्माभिः यत् क्रियते श्रीचक्रस्य षोडश नित्यानाम् अर्चनादिकं क्रियते तत्सर्वं तैत्तिरीय ब्राह्मणे आसाम् उल्लेखः वर्तते। तो तत्र वैदिकाः पर्यायाः सन्ति। प्रपा पीपी सिनीवारा काकुः सिनीवाली ये षोडश नित्यानाम् अभिधानानि सन्ति। किन्तु तत्र सर्वेषाम् अधिकारः नास्ति। तत्र त्रिषु एव यस्य तृतीयं जन्म अभवत् वानप्रस्थ अत्र महाव्रतानन्तरं भवति औपनिषत् उपासनासु अधिकारः। अस्य कृते केचित् इदानीं उत्तरभारते तु केचन एव अवशिष्टाः दक्षिणे केचित्सु साखीयेषु तदनन्तरं गृहस्थानन्तरम् उत्पादितपुत्रवतां यस्य केशेषु सिताः केशः श्वेतः जातः तेषां कृते औपनिषत् संस्कारः भवति। महदुक्तं महद्व्रतं तदनन्तरम् औपनिषत् संस्कारः तदनन्तरम् औपनिषत् ब्रह्मविद्या उपास्यते। श्रद्धा तस्य श्रद्धा इत्यस्य व्याख्यानावसरे एवं प्रोक्तं तपः श्रद्धे ये उपवसत्यरण्ये शान्ता विद्वांसः भैक्षचर्यं चरन्तः तेषामसौ विरजो ब्रह्मलोको नयेषु जिह्मं अनृतं न माया। तो
एवं गुरुक्रमात् प्राप्ता ब्रह्म विद्या एकस्वयम् अस्य अर्थः गुरोः जप पूजादि क्रम प्राप्तः गुरुणा यथा जप पूजादिकं क्रियते तथैव शिष्यं प्रति अपि इतः परं त्वया करणीयं यथा मया क्रियते मम हृदयं व्रतं ते ददामि ये व्रतं ये अस्य मंत्रस्य ये मंत्रः पठ्यते उपनयन दीक्षा इत्यादि समये अस्य अयमेव अभिप्रायः मम हृदयं व्रतं ते ददामि मया एतावता अद्यावधिकं यत् अनुष्ठितं भगवतः यद्देव्याः वा यादृशी अर्चा पूजा व जपहोमादिकं कृतम् इतः परं त्वया अपि तथैव करणीयम् क्रमाप्य गुरोर्जपपूजादिकं तत्र गुरोः जपपूजादिकम् अत्र गुरोः यथा पूजनं भवति गुरोः गुरुपादुकायाः समर्चनं पंचमुद्रा सुमुख सुवृत्त चतस्र मुद्गर धेनु इत्यादि मुद्राणां प्रदर्शनपूर्वकं गुरवे याभिः मुद्राभिः गुरुभ्यः पंचोपचाराणि समर्प्यन्ते सुमुखादिभिः सुमुख सुवृत्त चतस्र मुद्गर धेनु गरुड़ गंध पुष्प धूप दीप गंध पुष्प धूप दीप नैवेद्यादीनि गुरवे समर्प्यन्ते रक्तशक्तियुक्ताय गुरुः समर्च्यते तत्र गुरोः भवति स्वात्मनिरूपणहेतव् इव तत्त्वं शास्त्रानुसारं यद्वा शास्त्राणाम् आगमसम्मतं व्याख्यानं भवति गुरोः मुखारविन्दात् तो गुरुः भवति स्वात्मनिरूपण हेतुः परमगुरुः गुरोरपि गुरुः भवति स्वच्छ विमर्श हेतवे गुरुणा यत् उपदिष्टं तत् स्वयं स्वात्मनि किम् आत्मन्येव आत्मानम् अनुपश्येत तो एवम् आत्मन्येव आत्मानम् अनुपश्येत इति अस्य कृते बलं प्राप्यते परमगुरूणां सपर्यया परमेष्ठगुरूणां सपर्यया किं प्राप्यते आत्मारामपञ्जर विलीन तेजसे परम गुरवे नमः परमगुरु परमेष्ठ गुरवे नमः परमेष्ठ गुरुः भवति स्वात्माराम पंजर विलीन तेजसा अर्थात प्रपंचो परम गुरु दृष्टिया किं भवति प्रपंचो यदि विद्येत निवर्तेत न संशय माया मातृमिदं सर्वम् अद्वैतं परमार्थता ये परम गुरुः दृष्टिर्भवति शिष्यः अपि परम गुरुः आराधकः सन् तादृशम् एव भावयति आत्मानं निष्प्रपंच प्रपंचातीतम् अध्वातीतो भवेत् शिवः गुरुः शिवरूपेण गुरुः अध्वातीतः भवति अदैव शिष्यः अपि अध्वातीतः स्वात्मानं प्रत्यभिज्ञातुं समर्थः जायते गुरुक्रमः द्विप्रकारः एकस्तु गुरुक्रमः किं गुरोः जपपूजादि क्रम प्राप्त्या गुरोः सकाशात् गुरुः तत्र क्वचित् वाक्यश्रेष्ठत्वेन गुरोः अत्र गुरोः सकाशात् इत्यपि अस्य संगतिः लगति किम् गुरोः सकाशात् गुरोर्जपपूजादिक क्रम प्राप्त्या गुरुक्रमेण जपपूजादिकं यत् प्राप्यते तत्र सहार्थे तृतीया गुरोज प्राप्त्या इत्यर्थः वेदाभिषेक युञ्जीत योगांश गुरोपदिष्टान् अत्र गुरोः उक्त्या केवलम् उक्ततया न फलकांक्षया इत्यर्थः गुरु ये आरम्भ एव तत्र फलादीनां फलाभिसन्धि सहितं किमपि न विधेयं फलाभिसन्धिरहिता गुरोः वाक्यं प्रमाणीकुर्वन् गुरुणा यदुपदिष्टं तदेव करोमि इति मत्वा अनुष्ठानादिकं विधेयम् अच्छा जी बॉबी भट्ट जी जी स्वामी चरण ये प्रबंधस्य क्रम प्रयोग क्रम दीपिका तो ये तद्दिनं पठितम् अस्माभिः हकार सकार रकार ऐंकार जी अस्य संग्रह श्लोकः वर्तते एकैकं यदि वा पृथक् क्रमगतं यद्वा स्थितं व्युत्क्रमात् सव्यञ्जना व्यञ्जनं तो तत्र वाग्भव मंत्रम हकार सकार रकार ऐंकार अस्य साधन विधि फलम अधीतम अस्माभिः कामराज मंत्रम हकार सकार लकार ककार लकार और हृलेखा
अस्य साधना अत्र निष्कीलम और सकीलम द्विप्रकारः वर्तते। अर्थात सकीलम ककार लकार रहितम तृतीयं भवति और तद्भवति एकस्तु पृथक पृथक वर्तते। हकार सकार लकार पूर्णाक्षराणि सन्ति और क्वचित् हकार सकार ककार लकार इति सर्वेषां सर्वेपि हलन्ताः अतएव एकवारम् एव येषाम् उच्चारणं स्यात्। सो अस्यापि अस्माभिः प्रयोगानुष्ठानादिक्रमः प्रयोगविधिः अस्माभिः अधीतम्। नवत्रिंशत्तमः श्लोकः तु जातः स्वामी चरणाद्य 40 श्लोकः वर्तते। 40 जी योने परिभ्रमितकुण्डलिरूपिणीं तां रक्तामृतद्रवमुचा निजतेजसैव व्योमस्थलं सकलमप्यभिपूर्य तस्मिन् आवेशमंशुवशयेत् वनिता नरांश्च। योनेः अत्र अन्त्यबीजस्य साधनम्। अन्त्यबीजः किम्? अन्त्यबीजं हकार तकार रकार औकार। यद्वा अन्त्यबीजं भवति अन्त्यबीजं हकार सकार रकार औकारः क्वचित् सानुस्वारः वर्तते। तो प्रायशः अत्र यत्र दक्षिणामूर्ति ऋषिः तत्र भवति विसर्गः, यत्र हयग्रीव ऋषिः तत्र भवति अनुस्वारः, यत्र दक्षिणामूर्ति ऋषिः हयग्रीव ऋषिः तत्र अनुस्वारः विसर्गश्च, यत्र हयग्रीव ऋषिः तत्र केवलं विसर्गमात्रम्। संप्रदायक्रमेण भवति अनुस्वार विसर्गः उभयोश्च संयोगः। मूर्ध्नो तद्वा दशान्तो दितशशधरबिम्बस्थयोनौ स्फुरन्तं संवीतं व्यापकार्णैर्धवलरुचिमकारस्थितं बीजमन्त्यम्। अत्र मकारस्थितम् इत्यस्य अर्थः अकार अकारे वाग्भवम्, उकारे मध्यम कामबीजम् और मकारे शक्तिबीजम् एवमेव अस्य अर्थः स्फुरति। यद्वा मकारस्थितं बीजमन्त्यम् अति बीजमन्त्यं मकारस्थितम् इत्यनेन सानुस्वारः अपि केषाञ्चित् मते गृह्यते। यदि मकारो मोनुस्वारः इति सूत्रेण रामसलायजी सन्ति कि मोनुस्वारः, तो अनुस्वारः मकारः अपि भवति न वा? ये मोनुस्वारः इत्यस्य किं वर्तते, वृत्तिः स्मर्यते केनचित्? मान्तस्य पदस्य अनुस्वारो हलि। मान्तस्य पदस्य अनुस्वारो हलित् अर्धं भवति। तत्र हल् मकारः हलन्त मकारे एव अनुस्वारः। सत्यम् एवमेव। तो अत्र ये केचित्सु तत्र देशभाषानुरोधेन तत्र नासिकः गकारः इत्युच्यते। ऐङ्ग ऐङ्ग इति अशुद्धं जपन्ति। ऐङ्ग इति उच्यते गकारः गकारान्तं कख गकारस्य अन्तिमो वर्णः तत्तु अशुद्धं भवति। अर्धमकार एव तावत् स्यात्। तो अर्धमकार एव मन्ये अत्र मकारपदेन अत्र अभिप्रेतं। मकारस्थितं बीजमन्त्यं ध्यात्वा सारस्वताच्छामृतजललुलितं दिव्यकाव्यादिकर्ता नित्यं क्रीडापमृत्यो ग्रहदुरितविकारान्निहत्याशुमन्ति। क्रीडादिकं ग्रह क्रीडा अपमृत्युः ग्रह दुरित अपमृत्यु ग्रह दुरित विकारान् मन्त्री आशु निर्दहति। अस्य तृतीय तार्तीय शक्तिबीजस्य अस्य बाडवबीज इत्यपि नाम भवति। शूलं त्रिशूलम् अस्य बहवः एकैकस्य बीजमन्त्रस्य बहवः पर्यायाः सन्ति। तत् बीजनिघण्टु इति ग्रन्थे तो अस्य तार्तीयस्य बीजस्य अयमेव फलम्। इदानीं योनिचक्रे योनि परिभ्रमितकुण्डलिरूपिणीं तां रक्तामृतद्रवमुचा निजतेजसैव व्योमस्थलं सकलमप्यभिपूर्य तस्मिन् आवेशमंशुवशैर्वनिता नराश्च।
योनि त्रिकोणान्तर्गतं त्रिकोणे अभ्यन्तरे आदौ मूलाधारे भवति षड्चतुर्दलपतनं तस्य मध्ये कर्णिका भवति तस्मिन् कर्णिकायाः अभ्यन्तरे कुण्डलिनी रूपेण स्थिता भवति ये मूलाधार विश्रांति स्थलं भवति वाममार्गे विश्रांति स्थलं भवति सहस्रारं विश्रांति स्थलं भवति दक्षिणमार्गे और कौलमार्गे एक गुह्यमार्गं वर्तते काश्मीरकानां तत्र भवति स्वाधिष्ठानं विश्रांतिस्थानं यथ षट्पत्रं कमलमुदितं तस्य या कर्णिकाख्या तो षड्दलं पद्मं भवति स्वाधिष्ठानचक्रे तस्मिन्नन्तःप्रथितमुदरे यत्तदोङ्कारपीठम् तो द्युमणि नियताभः तस्मिन् द्युमणिः सूर्यसदृशः प्रकाशः भवति तस्मिन् भवति त्रिकोणं त्रिकोणस्य अभ्यन्तरे ओङ्कारपीठम् ओङ्कारपीठस्य अभ्यन्तरे अर्थात् अनुस्नाद नाद नादांत अनुस बिंदु नाद नादांत परतरा भगवती तस्मिन्नन्तः प्रथितमुदरे श्यामाकारां सकलजननीं सन्ततं भावय प्रथितमुदरे यत्तदोङ्कारपीठं तस्मिन्नन्तः कुचभरनतां कुण्डलीतः प्रवृत्ताम् येषां दैनिक आहनिकादौ कुण्डली मूलाधारम् आरभ्य सहस्रारपर्यन्तं स्थाप्यते और तदनन्तरं मूलाधारे पुनः विश्रान्तिस्थानं भवति तावदेभ्यः कुलाचाराः पाल्यन्ते तत्र तर्पण इत्यादिषु बाह्यार्चनादौ इमे निरताः भवन्ति यावदायु और अन्तिमे समये एतेषां मोक्षः भवति एभ्यः कुण्डलिनी शक्ति यदानीम् इमे आसन्नाः मरणासन्नाः तदानीमेव भ्रूमध्यपर्यन्तं सहस्रारेव उत्थाप्य तत्र मुक्ताः भवन्ति तो एवं त्रिस्थानेषु भवति विश्रामस्थानं समयिनां सहस्रारे कौलानां वाममार्गे मूलाधारे और गुह्याचारे कौलाचारे स्वाधिष्ठाने तो तत्र योनेः परिभ्रमितकुण्डलिनी रूपिणीं तां रक्तामृत अवमुचा निजतेजसा एव सकलं व्योमस्थलं परिपूर्य व्योमस्थजलं सकलम् अभिपूर्य तस्मिन् वनिताः नरान् च आवेश्य मंशु वशयेत अस्य स्वाधिष्ठाने साध्यचिन्तनं विधाय गुह्यस्थितां वामदनस्य बीजं जवारुणं रक्तसुधां स्रवन्तं विचिन्त्य तस्मिन् विनिवेश्य साध्यं वशीकरत्येव विदग्धलोकः एवं स्वाधिष्ठानचक्रे ये गुह्यस्थितम् इति अत्र गुह्येन्द्रिय इत्यनेन स्वाधिष्ठानमेव तत्र अभिप्रेतम् स्वाधिष्ठाने वशीकरणं स्वाधिष्ठाने साध्यं विचिन्त्य अस्य मंत्रस्य अनुष्ठानेन वश्यं भवति राजवश्यं भवति चित्ताम्बुजे देवी चिन्तनम् अनयं बीजमथेन्दुकुन्दविशदं संचिन्त्य चित्ताम्बुजे तद्धूतां धृतपुस्तकाक्षवलयां देवीं मोहस्तनमुखात् उद्यन्तं निखिलाक्षरं निजमुखेनानारतस्रोतसाम् निर्यान्तञ्च निरस्त संस्कृतिभयो भूया स वाग्वल्लभः मूलाधारे स्वाधिष्ठाने यदानीं क्रियते स्वाधिष्ठाने चिन्तनेन स अतीव वाग्मी और अतीव किं भवति वाग्वल्लभः वाचस्पतिरिवापरः जायते हृदयकमले ध्यायन्ति ये त्वां पाण्डुरपण्डरीकपटलस्पष्टाभिराम प्रभमेदो सहस्रार्चक्रेषां ध्यानं दिव्याः भिन्नानां भिन्नभिन्नध्यानानां तत्सच्चक्रेषु ध्यानं विधाय तत् अस्य फलानि भवन्ति काम्यानि अपि भवन्ति अर्थात् अस्य को अर्थः तो सर्वत्र निष्काम एव सर्वत्र स्यात् तो नहीं निष्काम यदि कश्चित् ऐहिकम् अपि साधितुम् इच्छया साधितुम् इच्छेत् चेत् तो तर्हि अपि भगवत्या एव आश्रयः विधेयः
तत्र पश्यादीनां कृते कश्चित् देवताविशेषम् अन्य उपायान्तराणि न समाश्रयेत्, किन्तु भगवत्या आराधनया एव सर्वं पश्यति। एवं षट्चक्रेषु कस्मिंश्चित् चक्रे कस्य कीदृशं ध्यात्वा किं फलं भवति इति आगमशास्त्रे असकृत् तत्र बहुविधं निरूपितम्। मूलाधारे भूमिलाभः भवति, स्वाधिष्ठाने योगी जलात् उपरि जले कदानीमपि न निमज्जते, जलम् उत्तरति। स्वाधिष्ठाने और मणिपुरे भी बहु विभवः योगिना प्राप्यते, यस्य मणिपुरे स्थितिर्भवति योगिनः स अतीवाढ्यः जायते। हृदयकमले यथा योगी किं भवति, हृदयकमले अतीव वाग्मी, स अत्यधिकः धुरन्धरः विद्वान् जायते। समुन्मीलित संविद कमलं करन्दैकरसिकः भजे हंसद्वन्द्वम्। हंसद्वन्द्वम्, हंस और राजहंस उभयोः संवादात्मकम् एव अष्टादश विद्यास्थानानि भवन्ति। यः अनाहतचक्रेनादश्रवणादि विधौ देवीम् आराधते स अतीव धुरन्धरः पंडितः जायते। एवं गूढ़विज्ञानं रहस्यागमानां ज्ञाता भवति स्वाधिष्ठाने चिन्तनेन, आज्ञाचक्रे चिन्तनेन प्रत्यहत आज्ञा सिद्धिर्भवति, और एवं सहस्रारि चिन्तनेन मोक्षः भवति। तो भगवत्याः तत्तत् चक्रेषु तत्तत् अनुरूपं ध्यात्वा भगवत्याः किं भवति, अनुरूपं फलं भवति। तो ऐहिकार्थम् अपि भगवती एव, भवो वा मोक्षो वा भवतु भवतीमेव भजता। भवार्थम ऐहिकार्थम अपि और परमार्थाय अपि सर्वेभ्यः भगवती एव सेवनीया। तो अद्य सार्धसप्तवादनं जातम्, अद्य एतावता विरमिष्यामः। ओम नमो हम पदार्थाय लोकानां सिद्धिये तवे सच्चिदानन्दरूपाय गुरवे बुद्धिसाक्षिणे। ओम नमः शिवाय सततं पंचकृत्य। ओम नमः शिवाय। ओम नमो हम पदार्थाय लोकानां सिद्धिहेतवे सच्चिदानन्दरूपाय शिवाय परमात्मने। ओम नमः शिवाय सततं पंचकृत्य विधायिने चिदानंद घनस्वात्म परमार्थावभास। नारायण प्रमन्ते स्वाम्पं नमो नारायण स्वाम्पदा तस्य शोधनं क्रियते स्वाम्पदा मैं आये सर्वोपरि यत् मया चित्रं प्रेषितं तदैव तत्र प्रकाशनीयम्। जी स्वाम्पदा तदेव क्रियते सर्वोपरि धर्मात्र स्वामी चरणानां पूजा। तर्हि मया उपरि ये श्लोकं कुत्रापि तदुपासनव्यसनिता हे प्रिय देवी जी स्वाम मा शास्म्यतु इति परिष्टा तदा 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 स्थानं नोपलभ्यते, यथा क्रमं न कर्तुं शक्यते स्वाम्पदा। एकस्मिन् कोणे कर्तृस्वामिनाम् अपरस्मिन् कोणे बस नैव उपरि सर्वोपरि कर्पात स्वामिनां तस्य दर्शनात् माधवाश्रम स्वामी चरणानां तस्य सर्वार्थः अस्मदादि कस्मिन् कोणे। और एक चित्रं समीचीनं नास्ति, मनोहरं नास्ति। तदेव तद् संकुचितं कि पदं इति विषये करोति यदापि स्यात् चित्रेति स्थाने केवलं श्रीचक्रम् एव तावत् जी जी श्रीचक्रस्य एव तावत् तत्र मुद्रणं क्रियते। अन्यत् तु समीचीनम्, अन्यत् सर्वं समीचीनं चलति। प्रीते भवन्तं साक्षात् करिष्यामि स्वाम्पदा। अच्छा, और ये भवता तत्र संशोध्य एव तत् परानन्दमण्डली इत्यस्य उद्देश्य इत्यादिकं जी फाइला तत्सर्वं समीचीनं, तत्तु समीचीनं प्रतीयते। तस्मिन् काचित् त्रुटिः स्यात् चेत् तद् भवता स्वपार्श्वात् स्वयमेव संशोध्यते। जी स्वाम्पदा क्रियते स्वाम्पदा। ओम नमो नारायण स्वाम्पदा। नारायण।